गीता सातव्या अध्यायाचे महत्त्व काली संकुकर्ण नावाचा व्यापारी जेव्हा व्यापारानिमित्त दूर देशामध्ये जातो व त्याच देशामध्ये सर्पदंशाने त्याचा मृत्यू होतो त्याच्यासोबती कालांतराने गावी आल्यानंतर त्याच्या घरी येऊन ही वार्ता सांगतात तेव्हा त्याच्या मुला अत्यंत दुःख होते व त्याचा मुलगा ज्या स्थळी वडिलांना सर्पदंश झालेला आहे ते स्थळ पाहण्यासाठी म्हणून नेत तेव्हाच त्यास असे आढळते आपले वडील त्या स्थळी सर्पयोनीला प्राप्त झालेले आहे तेव्हा मुलगा त्यांना त्या योनीतून उद्धार करण्यासाठी उपाय विचारतो तेव्हा सर्पयोनीतील वडील उत्तर देतात की हे पुत्र घरी गीतापाठी लोकांना घेऊन ये व गीतापाठ करून त्यांना यथोचित अशी दक्षिणा दे वडिलांनी सांगितल्याप्रमाणे मुलगा आपल्या घरी गीतापाठी साधकांना घेऊन गी। येतो व त्यांच्याकडून गीतेचा विशेषतः सातव्या अध्यायाचा पाठ करून देतो ज्या क्षणी गीतेच्या सातव्या अध्यायाचा पाठ होतो क्षणी त्याचे असणारे वडील हे सर्पयोनीतून त्यांचा उद्धार होऊन वैकुंठधामाला ते प्राप्त होतात असा आहे गीतापाठाच्या महिमा ज्यादे प्राख्यान इतरान सा श्राद्धा मध्य सतवा पाठ अवश्य पठन करावा असे शास्त्रा संगित है अथ सप्तमोध्याय श्री भगवान उवाच मय्या सप्तमना पार्थ योगम युजन्मदाश्रय असंशय समग्रम यथाज्ञासी दक्षिण ज्ञानम तेहम स विज्ञानम इदम यज्ञात्वानेह भूयन्यत ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्तितत्त्वतः भूमिरापो न लो वायुः कर्मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो एदं धार्यते जगत एतद्योनीभूतानि सर्वाणित्युपधारय अहं कृत्नस्य जगतः प्रभो प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगण इव रसोऽहमप्सुगान्तय्य प्रभाक्मि सूर्ययोः प्रणवः सर्ववेदेषु शब्दखे पौरुषं नुषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनसर्वूतेशु तप्चास्मी तपस्वु बीज मामूतापा सनातनम बुद्धिर्बुद्धिमतास्मी तेजस्तेजस्वी नामहम बल बलम चाह कामराग विवर्जिता धर्म विरुद्ध भूतेषु कामोस्मे भरतर्षभ ये जवा राजशास्ता माश्चे मत्त एवेत्यदान् बिद्धि न त्वहं तेषु ते मयि तिभिर्गुणमयैर्भावै एभिः सर्वमिदं जगत मोहितं नाभिजानाति मामेभ्यः परमव्ययं दैवीहेषा गुणमयि मम मायादुरत्यया मा मे भये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृज्ञो मूढोः प्रपद्यन्ते नरधमाः माये अपहृतज्ञानाः आसुरं भावमाश्रिताः चतुर्विदा भजन्ते मां जना सुकृतनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तः एकमक्तिर्विहिष्यते प्रियो हि ज्ञानि नृत्यर्थम् अहं स च मम प्रियः उदारः सर्व एवैते ज्ञानीत्वात्मयमेव मतम् आचीतस्य हि युक्तात्मा मामेवानुत्तमा गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैः कृतज्ञानाः प्रपद्यन्त्यन्यदे गुरोः तं तं नियममास्थाय प्रकृत्यानियत सया यो यो ह्यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विददाम्यहं सतया श्रद्धया युक्तः तस्याराधानमीहते लभते ततः कामान् वयैव विहितान् हितान् अन्तवत् फलं तेषां तद्भवत्यल्पमेधसां देवान्देवयजो यान्ति मत्तप्ताः यान्तिमहमपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तः मा ममाव्ययमनुत्तमं नाहं प्रकाशः सर्वस्य योगमाया समाहृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां द्विवेदन कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति पुरन्तप येषां द्वन्द्वगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्तोः भजन्ते मां दृढप्रदोः जरामरणमोक्षाय मामाश्रित्य यदन्ति ये ते ब्रह्म अध्यात्मं कर्मचाखिलं साधिभूतादिदैवं मां साधियज्ञं च विदुः प्रयाणकले विजमां व्यक्तते तसः ॐ दत्सद इति श्रीमद्भगवद्गीतासूपणयत्थु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः ॐ शा शि शान्तिः